श्री शनि भार्या एवं शनि स्तोत्र। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते
सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवते कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटके चापि अजामहिषे तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवते कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटके चापि अजामहिषे तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते।
यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवते कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलहि कंटके चापि अजामहिषे तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवते कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलहि कंटके चापि अजामहिषे तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल
स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिस्तौते तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशकस्यापि पिप्पलादौ महामुनिः शनैश्चरकृता पीडा न भवते कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलहि कंटके चापि अजामहिषे तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते।